योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः, तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य परमया करुणया विभोर्वात्सल्येन च अद्य पुनरेकवारं परमपावनेऽस्मिन् भाद्रपदमासे शुक्लपक्षे स्मार्त एकादश्यां परं द्वादश्यां तिथौ भौमवासरे एतदनुसारं सेप्टेम्बर् मासस्य 26तमे दिनाङ्के 23 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं जीवनं मङ्गलं कर्तुं वयं यतामहे। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। अत्र भगवत्पादाः आत्मतत्त्वं चर्चयन्ति। तर्हि कोऽयमात्मा, कीदृशोऽयमात्मा? तर्हि यम् आत्मानम् अज्ञात्वा जीवनं सफलं कर्तुम् अन्यः उपायः मार्गः एव नास्ति, तादृशः अयम् आत्मा। अर्थात् एकमेव लक्ष्यम्, एकमेव कार्यम्, एकः एव हेतुः एतस्य जीवनस्य वर्तते, यदस्माभिः स्वजीवने स्वजीवनं सार्थकं कर्तुम् आत्मतत्त्वं ज्ञातुम् एव सर्वदा यत्नः कर्तव्यः अस्ति। तर्हि अपरोक्षानुभूत्या अपरोक्षज्ञानेन अनुभवेन एतस्य आत्मतत्त्वस्य स्वस्वरूपानुसन्धानं कर्तुं च अयमेकः मार्गः अस्ति। स्वस्वरूपानुसन्धानम्। कोऽहम् इति प्रश्नस्य उत्तरं यत्र निहितमस्ति तादृशः अयम् आत्मा। उपनिषदाम् अपि डिण्डिम घोषः अस्ति यदत्र आत्मानं विद्धि, आत्मा वा अरे द्रष्टव्यः श्रोतव्यः मन्तव्यः निदिध्यासितव्यः। अतः मानवेन स्वजीवने अयमेकः एव पुरुषार्थः कर्तव्यः। एतस्यां दिशि एव चिन्ता कर्तव्या,
एतदेकमेव चिन्तनं कर्तव्यम्। स्वयं भगवान् श्रीकृष्णः अपि श्रीमद्भागवत महापुराणे 10 स्कन्धे उत्तरार्धे स्वदिनचर्यायां प्रातः ब्रह्म मुहूर्ते प्रबुद्धः भवति, जागृतः भवति, पश्चात् आत्मचिन्तनं करोति इति तत्र लिखितं वर्तते भगवता वेदव्यासेन। भगवान् रामः अपि वाल्मीकि रामायणे तत्र भवता वाल्मीकि मुनिना इदं प्रोक्तं वर्तते यद् रामः प्रातः उत्थाय आत्मतत्त्वचिन्तनपरायणो भवति। तर्हि एतेषां महापुरुषाणाम् उदाहरणं स्वीकृत्य अस्माभिरपि प्रातः इदमेव कर्म कर्तव्यं। भगवत्पादानां कृपाप्रसादेन तदेव भवति, किन्तु इदमेकं लक्ष्यं कर्तुं योग्यं कार्यं। कार्यशब्दस्य इयं व्युत्पत्तिः वर्तते। कार्यं नाम किं? तर्हि यत् कर्तुं योग्यमस्ति तत् कार्यमस्ति। तर्हि एतदेव कार्यं तादृशमस्ति यत् कार्यम् अस्माभिः प्रतिदिनं प्रातः कर्तव्यमस्ति। तत् प्रायः वयं कुर्मः, किन्तु एतस्य अनुभवः आवश्यकः, एतस्य कार्यस्य अनुभूतिः परमावश्यकी। इदमत्र प्रोक्तं वर्तते। ततः अग्रे भगवत्पादाः कथयन्ति ब्रह्माभिन्नत्वविज्ञानं भवमोक्षस्य कारणं येनाद्वितीयमानन्दं ब्रह्म सम्पद्यते बुधैः। अनुष्टुप् छन्दसि अयं श्लोकः वर्तते, किन्तु महत्त्वपूर्णः अस्ति। महापुरुषाणां प्रायः सर्वाण्यपि वचनानि महत्त्वपूर्णानि भवन्ति। अस्माभिः केवलम् एकमेव कार्यं कर्तव्यमस्ति, सावधानतया एतत् श्रोतव्यमस्ति। कदा कः शब्दः अस्माकम् अन्तःस्थलं गत्वा आत्मनः जागरणं कर्तुं शक्नोति तद्वयं न जानीमः। अतः प्रतिक्षणं यदि वयं जागृताः चेत् कदाचित् केनचित् एकेन श्लोकेन, केनचित् एकेन शब्देन वा तत् कार्यं सिद्धं भविष्यति यत् कार्यं सिद्धं कर्तव्यमस्ति। आदौ एतस्य श्लोकस्य पदच्छेदः। ब्रह्म अभिन्नत्व विज्ञानं भवमोक्षस्य कारणं येन अद्वितीयम् आनन्दं ब्रह्म सम्पद्यते बुधैः। बुधैः नाम प्राज्ञैः। आत्मतत्त्वविषये एव ये चिन्तनं कुर्वन्ति ते बुधपुरुषाः सन्ति। बुधपुरुषाः सन्ति। तर्हि अत्र उक्तं वर्तते संसारे जीवानाम् आवागमनम् अस्ति। संसरति इति संसारः। यत्र आवागमनं चलति सः संसारः। संसार शब्दस्य कः अर्थः? सम्यक् प्रकारेण सदा सर्वदा यत्र जीवः संसरति, आगच्छति, गच्छति, आगच्छति, गच्छति इति संसारः। एतस्मात् संसारात् मुक्त्यै आत्मज्ञानम्, आत्मरहस्यम्, आत्मविद्या, तत्त्वज्ञानं च आवश्यकमस्ति इति। तर्हि संसारात् मुक्त्यै इदमेकमेव कारणं वर्तते, येन एकेन कारणेन एव एतस्मिन् संसारे आवागमनं स्थगितं भविष्यति। तर्हि तत् कारणं किमस्ति? तत् कार्यं किमस्ति? तर्हि ब्रह्मणा सह सम्बन्धः, भगवता सह सम्बन्धः। विभोः तादात्म्यं भवति, एकत्वं भवति, अद्वैतभावः भवति चेदेव इदं कार्यं सम्यक्तया पूर्णतां यास्यति। अत्र उक्तमस्ति, किमुक्तमस्ति? तर्हि ब्रह्मणा सह अभिन्नत्वम्, ऐक्यम्, अनुभवपूर्वकं यद् ज्ञानमस्ति तद् ज्ञानम् अस्माभिः प्राप्तव्यमस्ति वा तस्य ज्ञानस्य अनुभूतिः कर्तव्या अस्ति। अभिन्नत्वम् अत्र अद्वैत शब्दः अस्ति, तस्य शब्दस्य एव प्रतिनिधित्वं करोति अत्र श्लोके अपरः अयम् एकः शब्दः, सः शब्दः अस्ति अभिन्नत्वम्। ब्रह्मणा सह अभिन्नत्वम्। जीवो ब्रह्मैव नापरः, अहं तस्यैव अंशः अस्मि, अहं ब्रह्मास्मि। अंशः अस्मि नाम सः एव अस्मि वा तदेव अस्मि। अहं ब्रह्मास्मि एवं तत्त्वमसि इति द्वयोः महावाक्ययोः अस्माभिः अभ्यासः कर्तव्यः भवति, जपः कर्तव्यः भवति। प्रज्ञानं ब्रह्म, अयमात्मा ब्रह्म। वाक्यद्वयमपि
महावाक्यरूपेण एव वर्तते ऋग्वेदस्य अथर्ववेदस्य, किन्तु यजुर्वेदस्य महावाक्यमस्ति अहं ब्रह्मास्मि, सामवेदस्य महावाक्यमस्ति तत्त्वमसि। एतेषां वाक्यानामेव अत्र प्रायः विस्तारः कृतः वर्तते, किन्तु ब्रह्मणा सह यदि मम अभिन्नत्वमस्ति, अहं सदा सर्वदा तदेव चिन्तयामि यद् अहं तस्य अंशः अस्मि, अहं तस्य अंशः अस्मि। अस्माभिः वक्तव्यं भवति, परमात्मनापि उक्तमस्ति ममैव अंशो जीवलोके, जीवः मम अंशः अस्ति इति परमात्मा वदति। तर्हि अस्माभिरपि वक्तव्यं भवति यद् अहमपि परमात्मनः अंशः अस्मि, परमात्मा अंशी अस्ति, अहम् अंशः अस्मि। ईश्वरः स्वपरिचयं ददाति, ईश्वरः कथयति जीवेन सह मम कः सम्बन्धः, तर्हि अस्माभिरपि तस्य सम्बन्धस्य समये समये उल्लेखः कर्तव्यः भवति यद् अहं विभोः। यथा ईश्वरः कथयति ममैव अंशो जीवलोके, तद्वद् अस्माभिरपि समये समये तत्रोक्तव्यं भवति। येन किं भवति, दृढीकरणं भवति, अनुभवः भवति। वाक्ये आगमिष्यति चेत् व्यवहारे आगमिष्यति, वाक्यमपि नोच्चार्यते चेत् व्यवहारः आचरणं तु कदा कया रीत्या भविष्यति इति महान् एकः प्रश्नः। अतः मध्ये मध्ये अस्माभिः वक्तव्यमस्ति। मन्दिरं गत्वा वारं वारं किमर्थं मन्दिरं गच्छामः, वारं वारं तत्र गत्वा अस्माभिः वक्तव्यं भवति अहं तवास्मि, अहं तवास्मि, अनन्याश्चिन्तयन्तो माम् इति किमर्थम् उच्यते। तर्हि वाक्ये अस्ति चेत् व्यवहारे आगच्छति, तद् दृढीकरणं भवति। यथा जपः, एकस्यैव मन्त्रस्य वारं वारं जपः कृत्वा अस्माभिः किं सिद्धं क्रियते, यदिदानीं मम प्रतिश्वासे अयं मन्त्रः अस्ति वा इयं स्थितिः अस्ति, नान्यथा संसारे सर्वं सरति, शिथिलं भवति। अतः तद् दृढं कर्तुम् अयम् एकः अस्माभिः नम्रप्रयासः प्रतिदिनं कर्तव्यः भवति। अत्र उक्तं ब्रह्मणा सह यदि अस्माकं सम्बन्धः अस्ति, एते एव प्राज्ञपुरुषाः सन्ति, एते एव बुधपुरुषाः सन्ति, इमे एव बुधाः सन्ति। के कुत्रचित् एकेन जनेन एकेन तत्त्वेन सह एव नैरन्तर्येण येषां सम्बन्धः अस्ति ते एव बुधपुरुषाः सन्ति। परिवर्तनम् इति संसारस्य नियमः, किन्तु बुधपुरुषाणां सम्बन्धः सम्पर्कः यत्र भवति तत्र वारं वारं परिवर्तनं न भवति, तत्र स्थिरता भवति, दार्ढ्यं भवति, स्थिरता भवति। अतः एते बुधपुरुषाः भगवत्पादैः उक्तं वर्तते। कः बुधपुरुषः, ब्रह्मणा सह यस्य सम्पर्कः अस्ति, यस्य सम्बन्धः अस्ति, एवं च यत्र ऐक्यमस्ति, यत्र अभिन्नत्वमस्ति, ते एव बुधपुरुषाः सन्ति, अन्ये न सन्ति। तर्हि अत्रापि अभिन्नत्वम्, ऐक्यस्य ज्ञानम्, ऐक्यस्य अनुभूतिः। त्वमेवाहं न संशयः, अहं तवास्मि इति न, त्वम् एव अहम्, अहम् एव त्वम्। एतादृशी स्थितिः, एतादृशी अवस्था यदा स्थिरा भवति तदानीम् अयं मार्गः दृढः भवति। अतः अत्र उक्तं त्रयः शब्दाः अन्येऽपि सन्ति। एकः अद्वितीयः आनन्दस्वरूपः ईश्वरः एकः एव अस्ति। अद्वितीयः, अभूतपूर्वः, अद्वितीयः न अर्थात् न द्वितीयः इति अद्वितीयः, स एक एव अस्ति। सृष्ट्यादौ अपि भवति, सृष्टिमध्ये अपि भवति, सृष्ट्यान्ते अपि भवति। ईश्वरः एकः एव अस्ति, अद्वितीयः अस्ति, तादृशः अन्यः कश्चित् नास्ति। विभोः तुलनां कर्तुम् अन्यत् क्षेत्रमपि नास्ति, क्षेत्रम् एव नास्ति। स अद्वितीयः आनन्दस्वरूपः, ईश्वरः आनन्दस्वरूपः, सदा सर्वदा सः आनन्दावस्थायां भवति इति कृत्वा कथयति त्वमपि आनन्दावस्थायां भव। यः यादृशः भवति सः तेनैव प्रकारेण व्यवहरति, कथयति, उपदिशति च। ईश्वरः सदा सर्वदा सच्चिदानन्दस्वरूपः अस्ति। तर्हि सः इच्छति यद् मम अंशः अपि सच्चिदानन्दस्वरूपः एव भवेत्। सः आनन्दावस्थायाम् अस्ति इति कृत्वा सः कथयति। भगवान् श्रीकृष्णः कथयति बाल्यावस्थायां यदा कारावासे मम जन्म अभवत्, साक्षात्
जन्माद्यस्य यतः जन्म लब्ध्वा साक्षात् तत् कारागृहं त्यक्त्वा मातरं पितरं त्यक्त्वा सः गोकुलं गतवान्, तथापि सः आनन्दावस्थायां वर्तते। त्यागस्य आनन्दः। यत् कर्तव्य कर्म अस्ति तेन कर्मणा आनन्दः। यदा यत् कर्तुम् आयाति तत् करोमि यथा सुखमिति अष्टावक्र गीतायां तत्र भवन्तः अष्टावक्र महर्षयः वदन्ति, जनकराजा वदति, इदं वचनमस्ति जनकराज्ञः, यदा यत् कर्तुम् आयाति तत् करोमि यथा सुखम्। आनन्दः। आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्चन इति अस्माभिः यः इदं वाक्यम् उच्चारितमासीत्, पश्चात् कालः समाप्तिं गतः। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्चन न बिभेति कदाचन इति कृत्वा अत्र उक्तम् ईश्वरः एकः अद्वितीयः आनन्दस्वरूपः। नपुंसकलिङ्गे यदि प्रयोगः क्रियते चेत् ब्रह्मणः इमानि विशेषणानि सन्ति, अतः एकम् अद्वितीयम् आनन्दस्वरूपं किं ब्रह्म वा ब्रह्मतत्त्वम्। तत्त्वशब्द नपुंसकलिङ्गे, ब्रह्मशब्द नपुंसकलिङ्गे, अतः इमानि विशेषणानि पुनः नपुंसकलिङ्गे भवन्ति। एकः ईश्वरः, अद्वितीयः ईश्वरः, आनन्दस्वरूपः ईश्वरः, किन्तु नपुंसकलिङ्गे एकं ब्रह्म, अद्वितीयं ब्रह्म, आनन्दस्वरूपं ब्रह्म। तर्हि तेन न केवलं यः पठति स विद्वान्, सद्ग्रन्थानां पठनेनैव इदं भवति इति न पठित्वा पुनः तस्य चिन्तनं, चिन्तनान्ते मननं, मननान्ते निदिध्यासनं चेत् ज्ञानस्य अनुभूतिः। वर्तमानकाले वयं पश्यामः, जनाः बहवः सन्ति, सद्ग्रन्थान् सेवन्ते, किन्तु अनुभूति विषये यदि प्रष्टव्यमस्ति चेत् तत्र न्यूना अस्ति, तत्र अभावः अस्ति, तत्र स्थिरता नास्ति। तर्हि इदमपि एकं स्थानं पदमस्ति, यस्य पदस्य यस्य स्थानस्य अस्माभिः प्राप्तिः कर्तव्या वर्तते। तत् स्थानं नाम अनुभूतिः, अनुभवः, पठितस्य अनुभवः। मया यत् पठितं तस्मात् भागात् मया अनुभवः कस्य कृतः। श्रीमद्भगवद्गीतायां 7मोऽध्यायः वर्तते ज्ञानविज्ञानयोगः। तत्र भगवतः इदमेव कथनमस्ति, यद् ज्ञानमस्ति तस्य ज्ञानस्य विज्ञानरूपेण नाम अनुभूतिरूपेण यदि प्राप्तिः अस्ति चेदेव तद् ज्ञानं ज्ञानमस्ति, चेदेव तद् ज्ञानं विज्ञानं भवति, नान्यथा न। विज्ञानशब्दस्य अर्थः भवति अनुभूतिपूर्णं ज्ञानं, विज्ञानं। तर्हि प्रातः अस्माभिः यत् श्रूयते, यत् पठ्यते वा आदीनम् अस्माभिः कदाचित् यस्य कस्यापि ग्रन्थस्य आराधना क्रियते, उपासना वा क्रियते चेत् पुनः तस्य अनुभूतिः कर्तव्या। कीटभ्रमरन्यायेन भवति। प्रश्नः भवति कदाचित्, भवत्सु केनचित् पृष्टं, पठित्वा पुनः तस्य पठितस्य अनुभवः, अनुभूतिः वा कया रीत्या भवति? तर्हि कीटभ्रमरन्यायेन भवति। अखण्डधारया तस्यैव चिन्तनं, यथा गोप्यः यत्किमपि कुर्वन्ति गोप्यः तत्र अखण्डतया भगवतः चिन्तनमस्ति। हरिशरणं हरिशरणमिति सनत्कुमाराणाम् अनवरततया चिन्तनमस्ति, स्मरणमस्ति। प्रह्लादः सर्वासु अवस्थासु भगवच्चिन्तनं करोति। गोप्यः गृहकार्यं कुर्वन्त्यः सन्ति, तथापि सर्वासु क्रियासु अखण्डधारया तैलबिन्दुरिवाम्भसि तद्वत् भगवच्चिन्तनमेव प्रसादयति। प्रातः भवति, पुनः इतः निर्गमिष्यति, वयं द्रक्ष्यामः। एतादृशः भविष्यति सः। पुनः गोचारणलीलायां गच्छति चेत् तत्र गत्वा एवं प्रकारेण सः कदाचित् गोचारणं तां च क्रियां साधयति, पुनः प्रत्यागच्छति, अनेन मार्गेण गच्छति, अत्र आगच्छति। वैष्णवानामपि तथैव वर्तते। बालकृष्णस्य सेवापरायणाः वैष्णवाः भवन्ति चेत् विविधान् शृङ्गारान्, पुनः राजभोगः, शयनम्, उत्थानं, प्रभो एतत् सर्वं भवेत्
तदर्थं ते वैष्णवाः सेवापरायणाः भवन्ति, येन कारणेन तेषां चित्तं सदा सर्वदा तस्मिन्नेव भवेत्। चिन्तनम् संसारस्य चिन्तनात् भगवतः चिन्तनं वरम्। संसारस्य चिन्तनं चिन्तनं नास्ति, चिन्ता अस्ति। भगवतः विचारः विचारः नास्ति, चिन्तनम् अस्ति, चिन्ता नास्ति। भगवान् कथयति, किं कथयति? मम चिन्तनं कुरु, तव संसारस्य चिन्ता न भविष्यति। वयं चिन्तां कुर्मः, चिन्ता निवारणमपि न भवति, भगवतः चिन्तनमपि न भवति। इतोपि भ्रष्टः ततोपि नष्टः, एकमपि कार्यं स्पष्टं सिद्धं च न भवति। अतः भगवान् कथयति गोपीभिः तत्कृतं, गोपीभिः तत्कृतं। किं कृतं? भगवत् चिन्तनं कृतम्। अतः चिन्ता नासीत्। प्रह्लादेन किं कृतं? सर्वासु अवस्थासु भगवत् चिन्तनं कृतम्, अतः तस्य जीवने चिन्ता नासीत्। हिरण्यकशिपुः वारं वारं चिन्तां गृहीत्वा आगतः, चिन्ता प्रेषिता। षण्डामरकौ इति गुरु स्तः प्रह्लादस्य। हिरण्यकशिपुना नियुक्तौ द्वौ गुरु षण्ड अमर्कः इति द्वौ, तेन तयोः माध्यमेन, ताभ्यां माध्यमेन वारं वारं चिन्ता प्रेषिता, किन्तु प्रह्लादेन न स्वीकृता। महापुरुषाः तथा कथयन्ति, शास्त्राणि तथा कथयन्ति। यदि वयं संसारे जीवामः, दुःखम् आगच्छति, एवं च कथयति दुःखं यदहम् अत्र समुपस्थितम् अस्मि, अहमत्र समुपस्थितम् अस्मि, तर्हि अस्माभिः तस्मै कथनीयं भवति, भवतु त्वम् आगतः किन्तु मया न स्वीकृतः। वक्तुं सरलमस्ति, किन्तु तदर्थम् अस्माभिः तस्यां दिशि प्रयासः कर्तव्यः भवति। अखण्डचिन्तनं भवति भगवतः, अद्वितीयस्य एकस्य आनन्दस्वरूपस्य ब्रह्मणः चिन्तनम् अनवरततया भवति चेदेव वयं चिन्तारहिताः भवामः, चेदेव इयम् अनुभूतिः भवति। अत्र अस्माभिः अनुभवः कर्तव्यः अस्ति। भवतु पूर्वम् अस्माभिः तथा कल्पितं वर्तते यत् संसारे बाह्यजगति अनुभवाः भवन्ति, किन्तु अध्यात्मजगति आभ्यन्तरजगति च अनुभूत्यः भवन्ति। अयं भेदः अनुभूति अनुभवयोः। तर्हि अत्र अस्माभिः तद् ज्ञेयमस्ति यत् ग्रन्थे स्थितं ज्ञानं, मस्तिष्के स्थितं ज्ञानं मम व्यवहारे, मम आचरणे, मम अनुभूत्यां कदा आगमिष्यति, कया रीत्या आगमिष्यति, तस्य चिन्तनम् एकेनैव प्रयत्नेन भवति। अस्माकं जीवनस्य केन्द्रबिन्दुः यदि आत्मा अस्ति चेदेव इदं भवितुमर्हति। देहः अस्ति, मनः अस्ति, बुद्धिः अस्ति, प्राणाः सन्ति, इन्द्रियाणि सन्ति, संसारः अस्ति, परिवारः अस्ति, कुटुम्बम् अस्ति चेन्न भवति। श्रीमद्भागवत महापुराणे बहुवारमिदम् आगच्छति यत् संसारे यस्य प्रीतिः अस्ति, मनसः स्वभावः अस्ति। कः स्वभावः? यदि संसारे अस्ति चेत् मन्दिरे नास्ति, भगवती नास्ति मनः। यदि मन्दिरे अस्ति, भगवती अस्ति, परमात्मनि अस्माकं मनः अस्ति चेत् संसारे नास्ति। उभयत्र मनः स्थातुं न शक्नोति, गच्छति, अटति, भ्रमति सदा सर्वदा, किन्तु दीर्घकालं यावत् एकस्मिन् स्थाने न तिष्ठति। नान्यथा भवत्सु कश्चित् तथा वदेत्, तथा नास्ति। मनः तु बहुषु स्थानेषु भवति। सा मनसः स्थितिः नास्ति। दीर्घकालं यावत् मनः कुत्र तिष्ठति तद् महत्त्वपूर्णमस्ति। यदि दीर्घकालं यावत् मनः संसारे तिष्ठति, एतस्य अर्थः अस्ति परमात्मनि भगवती मनः नास्ति। भक्ताः ये सन्ति तेषां भक्तानां मनः दीर्घकालं यावत् परमात्मनि स्थिरता आसीत् मनसः इति कृत्वा संसारे तेषां मनः नासीत्। मनसः स्वभावः। यदि संसारात् स्वीकृतं चेत् स्वीकृत्य पुनः यत्र स्थापितं तत्रैव पुनः स्थिरं न भविष्यति, कुत्रचित् तेन गन्तव्यं भविष्यति। इति कृत्वा परमात्मनि तत् संलग्नं भवेत्, तदेव वरम्।
परमात्मनि स्थापितं मनः चेत् संसारः न पीडयति, संसारे स्थापितं मनः चेत् तत्रैव तत्तु तत्रैव रमते, पश्चात् तत्तु तत्रैव भवति। अतः अस्माभिः निर्णयः कर्तव्यः भवति, समये समये आत्मदर्शनं कर्तव्यं भवति। यद् मम मनः आदीनं कुत्र कुत्र गच्छति इति महत्त्वपूर्णं नास्ति, किन्तु कुत्र गत्वा दीर्घकालं यावत् तिष्ठति तद् महत्त्वपूर्णम्। मंदिरं गच्छति, वयं मंदिरं गच्छामः, किन्तु यदा मंदिरं गच्छामः तस्मिन् समये यदि मंदिरे एव मनः अस्ति चेत् उत्तमम्। 10 निमेषात्मकः कालः, 15 निमेषात्मकः कालः वा अर्धघटिकात्मकः कालः अस्माभिः मंदिरे यापितः, साधनायां वा यापितः, सन्ध्यां कुर्मः, जपादिकं कुर्मः, किन्तु तस्मिन् समये मनः यदि तत्रैव अस्ति चेत् वरम् उत्तमम्। किन्तु मनः आगच्छति, सन्ध्यायाम् उपावेशयति, पश्चात् तद् अन्यत्र गच्छति, तथा न। अटित्वा भ्रमित्वा आगच्छति, तदपि महत्त्वपूर्णं न, किन्तु सः अधिककालं यावत् कुत्र तिष्ठति तद् महत्त्वपूर्णम्। इति कृत्वा कीटभ्रमरन्यायेन अस्माभिः उक्तं यत् कीटः अखण्डिततया भ्रमरस्य चिन्तनं करोति इति कृत्वा सः कीटः अग्रे गत्वा भ्रमरः भवति। तद्वत् अयं जीवः बहु दीर्घकालं यावत् ब्रह्मणः चिन्तनं करोति चेत् अयं जीवः ब्रह्मत्वमेव प्राप्नोति। ब्रह्मविद् ब्रह्मैव भवति, उपनिषदः वचनं। यस्य चिन्तनं कुर्मः तादृशाः भवामः, स्वभावः वर्तते। अखण्डिततया यस्य चिन्तनं भवति, अतः यः मनुष्यः यादृशः अस्ति तस्य अर्थः भवति तादृशं तस्य चिन्तनम् अस्ति, नान्यथा सः तादृशः न स्यात्। यः जनः, यः मनुष्यः यादृशः अस्ति तेन स्पष्टं भवति यत् तस्य चिन्तनं कीदृशम् अस्ति। कारणं यादृशं चिन्तनं तादृशः सः जनः। शास्त्रस्य चिन्तनम् अस्ति, प्रातः कालादेव शास्त्राणाम् आश्रयः अस्ति चेत् तादृशम् अस्माकं दिनयापनं भवति। संसारस्य चिन्तनम् अस्ति चेत् संसारी जनाः यादृशाः सन्ति तादृशाः वयमपि स्मः, किन्तु शास्त्राणां चिन्तनम् अस्ति चेत् शास्त्राणि यथा कथयन्ति तथा अस्माकं स्थितिः, मनस्थितिः, परिस्थितिः एतत् सर्वं तादृशमस्ति, तथा अस्ति। अतः अत्र इदं प्रोक्तं वर्तते यदस्माभिः यस्य चिन्तनं क्रियते तादृशाः वयं भवामः। यादृशं चिन्तनं तादृशा स्थितिः, तादृशी स्थितिः। ब्रह्मणः चिन्तनं चेत् तत्रैव अस्माकम् उपस्थितिः, तत्रैव अस्माकं स्थितिः। कस्यचित् एकस्य सिद्धान्तस्यैव चिन्तनं, प्रातः उत्थाय सद्ग्रन्थं गृहीत्वा कस्यचित् एकस्य सिद्धान्तस्य यदि अत्र स्थिरता भवति चेत् पुनः आदिनं तदेव चिन्तनं चलति चेत् दिनान्ते वयं तादृशाः भवामः। जीवनान्ते तादृशाः भवामः वा न भवामः, किन्तु प्रातः अस्माभिः यत् चिन्तनं प्रारब्धं तदेव चिन्तनं यदि आदिनं चलति चेत् शयनात् प्राक् वयं तादृशाः भवामः यादृशम् अस्माभिः आदिनं चिन्तनं कृतमस्ति। तत् प्रतिबिम्बितं भवति, अभिव्यक्तं भवति स्वप्नमाध्यमेन। यदि स्वप्नाः आगच्छन्ति चेत्, आगच्छन्ति एवं च तिष्ठन्ति चेत्, तिष्ठन्ति एवं च पुनः स्मरणे भवन्ति चेत् नान्यथा प्रश्नः नास्ति, चिन्ता नास्ति। किन्तु प्रातः कालादारभ्य रात्रिकालं यावत् अस्माभिः यस्य अखण्डिततया चिन्तनं क्रियते तादृशीरेव स्थितिः पुनः अस्माकं भवति। अतः एकः दिवसः तेन प्रकारेण यापितः, द्वितीयः दिवसः अपि तादृशः यापितः इति कृत्वा शनैः शनैः दिवसानां समूहः एव जीवनम् अस्ति, दिनानां समूहः जीवनम्। किन्तु उत्तमरूपेण तेषां दिनानां चिन्तनम् अस्ति चेत् उत्तमं जीवनं, परिपाकः उत्तमः, निष्कर्षः उत्तमः। अतः अत्र इदं स्पष्टम् उक्तं यदस्मासु सर्वेषु यत् जीवनतत्त्वमस्ति तत् तत्त्वम् एव ब्रह्मतत्त्वमस्ति। जीवनस्य तत्त्वं किं? ब्रह्मतत्त्वम्।
तद् ब्रह्म तत्त्वं सर्वेषु वर्तते, किन्तु तं प्रति वा तत् प्रति सर्वेषां यात्रा नास्ति, सर्वेषां यात्रा नास्ति। ईश्वरः अस्ति इति सर्वे जानन्ति, किन्तु ईश्वरं प्रति यात्रां कुर्वाणाः कति सन्ति? विरलाः सन्ति। सर्वे नेच्छन्ति, सर्वे न गच्छन्ति, सर्वे तां यात्रां न कुर्वन्ति। कारणं सर्वेषां यात्रा तादृशी भवेत् इति स्वयं ईश्वरोऽपि नेच्छति। यमेवैष वृणुते स तेन लभ्यः। ईश्वरं प्रति ते एव गच्छन्ति यान् जनान् ईश्वरः इच्छति, सर्वे न गच्छन्ति। ईश्वरः अपि विचारयति, मया अयं संसारः अपि चालनीयः वर्तते, सर्वे मां प्रति आगमिष्यन्ति चेत् मया निर्मितस्य संसारस्य किं भविष्यति? अतः अधिकाधिकजनाः तत्र गच्छन्ति। अत्र तु विरलाः भवन्ति। एतस्यां चर्चायां, एतस्मिन् प्रसङ्गे प्रातःकाले उत्थाय ब्रह्मचिन्तनं कर्तुं कति जनाः प्रवृत्ताः भवन्ति? विरलाः भवन्ति। संसारासक्ताः बहवः सन्ति। तर्हि परमात्मा कथयति, यथा मया तत् क्षेत्रं चालनीयमस्ति तद्वद् एतत् क्षेत्रमपि चालनीयमस्ति, किन्तु अत्र येषां वर्णं चयनमहं करोमि ते एव अत्र भवन्ति, सर्वे न भवन्ति। अतः अत्र इदमपि उक्तं वर्तते यत् ब्रह्मतत्त्वम् एकमस्ति, अद्वितीयमस्ति, आनन्दस्वरूपमस्ति इति त्रीणि विशेषणानि अत्र श्लोकेऽस्मिन् प्रतिपादितानि सन्ति। अन्यत् द्वौ शब्दौ स्तः। एकः शब्दः अस्ति अद्वैत शब्दः, द्वितीयः शब्दः अस्ति द्वैत शब्दः। भवतु द्वयोः शब्दयोः विषये सर्वैः बहु बहु न श्रुतमस्ति, तथापि द्वैत शब्दस्य अनुभूतिः, द्वैत शब्दस्य परिचयः प्रायः सर्वेपि धारयन्ति। द्वैत भावः सर्वत्र अस्ति। इदं मम, इदं तव, त्वं त्वम् असि, अहम् अहम् अस्मि, एतादृशः भावः इति द्वैत भावः। किन्तु त्वमेवाहं न संशयः, एतादृशः अद्वैत भावः कुत्रचिदेव भवति। रामायणे बहूनि पात्राणि सन्ति, किन्तु हनुमान् एकः एव भगवन्तं रामचन्द्रम् उद्दिश्य कथयति, त्वमेवाहं न संशयः। देहबुद्ध्या तु दासोऽस्मि, जीवबुद्ध्या त्वदंशकः, आत्मबुद्ध्या त्वमेवाहम् इति मे निश्चिता मतिः। तर्हि अत्र आत्मबुद्ध्या त्वमेवाहम् इति अद्वैत भावः। द्वैतस्य अनुभूतिः बहवः कुर्वन्ति, किन्तु अद्वैतस्य आनन्दः सर्वे न प्राप्नुवन्ति। अद्वैतस्य परिचयः भवति तदानीं कः आनन्दशब्दः इत्यस्य परिचयः भवति। आनन्दमय कोशे अपि आनन्दशब्दः अस्ति, सच्चिदानन्दरूपा इत्यत्रापि आनन्दशब्दः अस्ति, किन्तु द्वयोः मध्ये भेदः वर्तते। सुखस्य यदा कारणम् अस्माभिः अनुभूयते, यद् अहं सुखी अस्मि, यद् अहं प्रसन्नः अस्मि, अहम् आनन्ददशायां वा आनन्दावस्थायाम् अस्मि, किन्तु तस्य आनन्दस्य इदं कारणमस्ति। यदा कारणम् अभिव्यक्तं भवति तदानीं सः आनन्दः आनन्दमयकोशस्य आनन्दः अस्ति, किन्तु अकारणतया आनन्दः इति सच्चिदानन्दस्वरूपः, अर्थात् स्वरूपम्, अर्थात् अस्माकं या मूलस्थितिः अस्ति सा आनन्दः। ईश्वरः आनन्ददशायाम् अस्ति, सर्वासु अवस्थासु आनन्ददशायां वर्तते, आनन्दावस्थायाम् अस्ति। जन्माद्यस्य यतः मातरं पितरं त्यक्त्वा गच्छति कारागृहात्, तस्मिन् समयेऽपि सः आनन्दः। द्वारिकायां सुवर्ण नगर्यां द्वारिकायां तिष्ठति चेदपि आनन्दः। पुनः सा सुवर्णमयी द्वारिका पुनः जलनिमग्ना भवति चेदपि आनन्दः। प्रभासतीर्थमागच्छति आनन्दः, वृक्षस्याधोभागे तिष्ठति आनन्दः। कश्चित् भिल्लः व्याधः बाणं मारयति चेदपि आनन्दः। मम इच्छया एव त्वया बाणः चालितः। सर्वासु अवस्थासु सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरशुचिः। तर्हि अत्र तदेव प्रोक्तं वर्तते यत्
द्वैतस्य अनुभवः सर्वे कुर्वन्ति किन्तु अद्वैतस्य अनुभवः सर्वे न कुर्वन्ति। कः कर्तुं शक्नोति? यः चिन्तनपरायणः भवति, मननपरायणः भवति, निधिध्यासनपरायणः भवति, ज्ञानस्य साक्षात्कारं कर्तुम् इच्छति, स एव अद्वैतस्य। कीटः न जानाति किन्तु कीटः अद्वैत शब्दस्य प्रयोगं कृत्वा दर्शयति यत् मम चिन्तनं कीदृशं कालक्रमेण सः कीटः भ्रमरत्वं प्राप्नोति, कार्यसिद्धिं प्रकाशयेत्, सः सिद्धिं प्राप्नोति, भ्रमरत्वं प्राप्नोति। तद्वत् अयं जीवः प्रातः कालात् आरभ्य रात्रिं यावत् अखण्डिततया ब्रह्मणः चिन्तनं करोति, आत्मनः चिन्तनं करोति चेत् अयमपि कीटः भ्रमरः भवति। अत्र कीटः नाम जीवः, भ्रमरः नाम ब्रह्म। ब्रह्मविद् ब्रह्मैव भवति, तदत्र प्रोक्तं वर्तते। तर्हि अस्माभिः एतस्य प्राप्तस्य ज्ञानस्य अनुभवः कर्तव्यः वर्तते, काचित् अनुभूतिः कर्तव्या वर्तते। अहं ब्रह्मास्मि, अहं ब्रह्मास्मि इति जपेन न भवति, किन्तु जपः अपि तत्र प्रथमम् एकं सोपानं तु अस्ति, अनुभवः कर्तव्यः वर्तते। सा दशा, सा अवस्था अस्माभिः प्राप्तव्या वर्तते। यथा एकं नाटकं भवति, तस्मिन् नाटके कश्चित् विचारयति यद् मया रामचन्द्रस्य अभिनयः कर्तव्यः अस्ति चेत् रामस्य यादृशी भूषा वर्तते, यद् आभूषणम् अस्ति, यः व्यवहारः अस्ति, यथा रामचन्द्रः अकरोत् तथा तेन कर्तव्यमस्ति चेत् अभिनयेपि सः करोति। तद्वद् अस्माभिः अभिनयेपि एतदेकं तु कर्तव्यं भविष्यति, पश्चात् स्वतः भविष्यति। अतः अभिनयः कर्तव्यः भवति चेत् प्रथमं सोपानम् अस्ति, पश्चात् सः अभिनयः पूर्णतया व्यवहारे एव आगमिष्यति। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः पुनः अत्रैव विरमति। द्वाभ्यां श्लोकाभ्यां। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांतिः शांतिः शांतिः। ओम।